अथ 42 सर्गः। एवमुक्त्वा तु परुषम् मारीचो रावणम् ततः गच्छावेत्यब्रवीद्दीनो भयाद्रात्रिम् चरप्रभोः। दृष्टश्चाहम् पुनस्तेन शरचापासि धारिणा मद्वधोद्यतशस्त्रेण निहतम् जीवितम् च मे न हि रामम् पराक्रम्य जीवन् प्रतिनिवर्तते वर्तते प्रतिरूपोऽसौ यमदण्डहतस्य ते किम् नु कर्तुम् मया शक्यमेवम् त्वयि दुरात्मनि एष गच्छाम्यहन्तात स्वस्ति तेऽस्तु निशाचरा प्रहृष्टस्त्वभवत्तेन वचनेन स राक्षसः परिष्वज्य सुसंश्लिष्टमिदम् वचनमब्रवीत् एतच्छौटीर्ययुक्तम् ते मच्छन्दवशवर्तिनः इदानीमसि मारीचः पूर्वमन्यो हि राक्षसः आरुह्यतामयम् शीघ्रम् खगोरत्नविभूषितः मया सह रथो युक्तः पिशाचवदनैः खरैः प्रलोभयित्वा वैदेहीम् यथेष्टम् गन्तुमर्हसि ताम् शून्ये प्रसभम् सीतामानयिष्यामि मैथिलीम् ततस्तथेत्युवाचैनम् रावणम् ताटकासुतः ततो रावणमारीचौ विमानमिव तम् रथम् आरुह्याययतुः शीघ्रम् तस्मादाश्रममण्डलात् तथैव तत्र पश्यन्तौ पत्तनानि वनानि च गिरींश्च सरितः सर्वा राष्ट्राणि नगराणि च समेत्य दण्डकारण्यम् राघवस्याश्रमम् ततः ददर्श सह मारीचो रावणो राक्षसाधिपः अवतीर्य रथात् तस्मात् ततः काञ्चनभूषणात् हस्ते गृहीत्वा मारीचम् रावणो वाक्यमब्रवीत् एतद्रामाश्रमपदम् दृश्यते कदलीवृतम् क्रियताम् तत्सखे शीघ्रम् यदर्थम् वयमागताः स रावणवचः श्रुत्वा मारीचो राक्षसस्तदा मृगो भूत्वाश्रमद्वारि रामस्य विचचारः स तु रूपम् समास्थाय महदद्भुतदर्शनम् मणिप्रवरशृङ्गाग्रसितासितमुखाकृतिः रक्तपद्मोत्पलमुख इन्द्रनीलोत्पलश्रवाः किञ्चिदभ्युन्नतग्रीव इन्द्रनीलनिभोदरः मधुकनिभपार्श्वश्च कञ्जकिञ्जल्कसन्निभः वैदूर्यसङ्काशखुरस्तनुजङ्घः सुसंहतः इन्द्रायुधसवर्णेन पुच्छेनोर्ध्वम् विराजितः मनोहरस्निग्धवर्णो रत्नैर्नानाविधैर्वृतः क्षणेन राक्षसो जातो मृगः परमशोभनः वनम् प्रज्वलयन् रम्यम् रामाश्रमपदम् च तत् मनोहरम् दर्शनीयम् रूपम् कृत्वा स राक्षसः प्रलोभनार्थम् वैदेह्या नानाधातु विचित्रितम् विचरन् गच्छते सम्यक् शाद्वलानि समन्ततः रौप्यैर्बिन्दुशतैश्चित्रम् भूत्वा च प्रियदर्शनः विटपीनाम् किसलयान् भक्षयन् विचचारः कदलीगृहकम् गत्वा कर्णिकाराणि तस्ततः समाश्रयन् मन्दगतिम् सीता सन्दर्शनम् ततः राजीवचित्रपृष्ठः स विरराजमहामृगः रामाश्रमपदाभ्यासे विचचार यथा सुखम् पुनर्गत्वा निवृत्तश्च विचचारमृगोत्तमः गत्वा मुहूर्तम् त्वरया पुनः प्रतिनिवर्तते विक्रीडंश्च क्वचिद्भूमौ पुनरेव निषीदति आश्रमद्वारमागम्य मृगयूथानि गच्छति मृगयूथैरनुगतः पुनरेव निवर्तते सीतादर्शनमाकाङ्क्षन् राक्षसो मृगताङ्गतः परिभ्रमति चित्राणि मण्डलानि विनिष्पतन् समुद्वीक्ष्य च सर्वे तम् मृगायेऽन्येव नेचराः उपगम्य समाघ्राय विद्रवन्ति दिशो दश राक्षसः सोऽपि तान् मन्यान् मृगान् मृगवधे रतः प्रच्छादनार्थम् भावस्य न भक्षयति संस्पृशन् तस्मिन्नेव ततः काले वैदेही शुभलोचना कुसुमापचये व्यग्रापादपानत्यवर्तत कर्णिकारानशोकांश्च चूतांश्च मदिरेक्षणा
कुसुमान्यपचिन्वन्ती चचाररुचिरानना अनर्हावनवासस्य सातम् रत्नमयम् मृगम् मुक्तामणिविचित्राङ्गम् ददर्श परमाङ्गना तम् वै रुचिरदन्तोष्ठम् रूप्य धातुतनूरुहम् विस्मयोत्फुल्लनयना सस्नेहम् समुदैक्षता स च ताम् रामदयिताम् पश्यन्मायामयो मृगः विचचार ततस्तत्र दीपयन्निव तद्वनम् अदृष्टपूर्वम् दृष्ट्वा तम् नानारत्नमयम् मृगम् विस्मयम् परमम् सीता जगाम जनकात्मजा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 24 सर्गः।